इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी आदौ मुख्य वार्ताः नेपालदेशस्य प्रधानमन्त्री शेरबहादुर देउबा स्वकीय भारत यात्रायाः तृतीय दिवसे अद्य वाराणसी नगरं सम्प्राप्तवान् प्रशासनेन उक्तं यत् कदापि कुत्रापि प्रत्रालये धनसंचय योजना इत्यस्यां परान्तर्जालीय माध्यमेन धनस्य हस्तान्तरणादिकं अन्येष् कोषेष् अपि कर्तुं सक्षमाः सन्ति जनाः ह्यः संध्यायां देशस्य विभिन्नेष् भागेष् चन्द्रदर्शनत्वात् अद्यारभ्य मुस्लिम धर्मावलम्बीनां रमजानख्यः पवित्रमासः समारब्धः चीनदेशे कोरोनायाः 13,000+ नवीन प्रकरणानि पुष्टिं गतानि अद्य पाकिस्तानस्य राष्ट्रपतिना अलफ अल्विना प्रधानमन्त्रिणः इमरान खानस्य अनुशंसानुसारं सर्वाः अपि विधानसभाः भंगीकृताः अपि च श्रीलंका प्रशासनेन अभूतपूर्व आर्थिक संकटस्य मध्ये अशान्तिं दूरीकर्तुं फेसबुक ट्विटर समेत्य प्रमुख सार्वजनिक चरिष्णुतन्त्राणां प्रयोगे विरामः प्रदत्तः प्रियाः श्रोतारः देशे कोविड महामारी संकटं इदानीमपि पूर्णतो न दूरीभूतम् अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु अनवधानतां नैव आचरन्तु सहैव सुरक्षायाः उपायचतुष्टयस्य संकल्पं स्वीकुर्वन्तु पूर्णम् औषधीकरणं स्वीकुर्वन्तु मुखनासिकावरकं धारयन्तु सामाजिकदूरतां पालयन्तु पाणिपादं च यथासमयं प्रक्षालयन्तु अथ वार्ताः विशदीकृत्य नेपालदेशस्य प्रधानमन्त्री शेरबहादुर देउबा स्वीयाः भारतयात्रायाः तृतीय दिवसे अद्य वाराणसी नगरं सम्प्राप्तवान् मुख्यमन्त्रिणा योगी आदित्यनाथेन वाराणसी नगरस्य बाबतपुर विमानपत्तनस्थानके श्रीदेउबा इत्यस्य तस्य भार्यायाः डॉ आरजू देउबा इत्यस्याः अथ एकस्य उच्चस्तरीयस्य प्रतिनिधिमण्डलस्य स्वागतं विहितम् काशी विश्वनाथ मन्दिरे योगी आदित्यनाथः नेपालस्य प्रधानमन्त्री च तत्र पूजार्चनां कृतवन्तौ अत्रान्तरे नेपालस्य प्रधानमन्त्रिणा शेरबहादुर देउबा इत्यनेन काश्यां प्रचल्यमाणस्य जीर्णोद्धारकार्यस्य सूचना अपि प्रदत्ता प्रशासनेन उक्तं यत् कदापि कुत्रापि पत्रालये धनसंचय योजना इत्यस्यां परान्तर्जालीय माध्यमेन धनस्य हस्तान्तरणादिकम् अन्येष् कोषेष् अपि कर्तुं सक्षमाः सन्ति जनाः आराष्ट्रं प्रायशः 90% पत्रालयाः केन्द्रीकृत बैंकिंग इति कोषव्यवस्थया सम्बद्धाः सन्ति ध्यातव्यमस्ति यत् सम्पूर्णे देशे 58,000+ पत्रालयाः सन्ति येष् 90% केन्द्रीकृताः सञ्जाताः ह्यः संध्यायां देशस्य विभिन्नेष् भागेष् चन्द्रदर्शनत्वात् अद्य आरभ्य मुस्लिम धर्मावलम्बीनां रमजानाख्यः पवित्रमासः समारब्धः अवसरेऽस्मिन् उपराष्ट्रपतिः प्रधानमन्त्री च जनेभ्यः शुभेच्छाः प्रयच्छन्तौ उक्तवन्तौ यत् जनेष् शान्तेः सम्पन्नतायाः प्रसन्नतायाश्च वृद्धिः भवेत् मासोऽयं मुस्लिम पञ्चाङ्गानुसारं नवमः भवति श्रद्धालवः अस्मिन् मासे आदिनं व्रतिनः भवन्ति सूर्यास्तानन्तरं च ईश्वरं स्मृत्वा व्रतोच्छेदकं कुर्वन्ति चीनदेशे कोरोनायाः 13,000+ नवीन प्रकरणानि पुष्टिंगतानि एषा संख्या प्रथम प्रकोप लहर्याः अनन्तरं सर्वाधिका वर्तते चीनदेशस्य अर्थकेन्द्रभूते जनसम्मर्दादिकायुते शंघाई नगरे आवासीय क्षेत्रेष् पूर्णपिधानादेशः अस्ति विशेषज्ञानां मन्तव्यमस्ति यत् शंघाई नगरे प्रकोपस्य स्थितिः प्रथमलहर्याः वुहानतः अपि तीव्रतमा अस्ति कोरोनायाः अयं प्रकारः XE इति नाम्ना विश्वस्वास्थ्यसंघटनेन घोषितः यो हि प्रसारणानुगुणं कोविड 19 अपि तीव्रतरः अस्तीति मन्यते।
प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। श्रीलंका प्रशासनेन अभूतपूर्व आर्थिक संकटस्य मध्ये अशान्तिं दूरीकर्तुं फेसबुक ट्विटर समेत्य प्रमुख सार्वजनिक चरिष्णु तन्त्राणां प्रयोगे विरामः प्रदत्तः। वरिष्ठः आरक्षी अधीक्षकः निहाल थलुडुवा वार्ताहरान् संसूचितवान् यत् दूरसंचार नियामक आयोगेन सार्वजनिक तन्त्र साधनं निरस्तीकृतम्। अवधेयं वर्तते यत् ह्यः देशव्यापिनः गमनागमन विरोधानन्तरं अयं प्रतिबन्धः प्रसारितः, यतोहि आर्थिक संकटं निधाय सर्वकारस्य विरुद्धे प्रदर्शनं हिंसकं भूतम्। अयं गमनागमन रोधः सोमवासरं यावत् प्रातः षड्वादनं पर्यन्तं प्रचलिष्यति। अत्रान्तरे भारतेन श्रीलंका देशाय एक अरब डॉलर रूप्यकाणां ऋण सहायता प्रदानस्य घोषणा विहिता। राष्ट्रव्यापिनः सूच्यौषधीकरण अभियानान्तर्गतं साम्प्रतं यावत् आराष्ट्रं सार्ध चतुरशीति कोट्यधिक एकाब्ज संख्याकाः जनाः सूच्यौषधं लब्धवन्तः। केन्द्रीय स्वास्थ्य मन्त्रालयेन उक्तं यत् पादोन त्रयोदश लक्षाधिकाः जनाः ह्यः एव सूच्यौषधमिदं गृहीतवन्तः। विगतास् चतुर्विंशति होरास् एकादश शत जनाः नूतन कोविड ग्रस्तत्वेन पंजीकृताः सन्ति। आहत्य सक्रिय प्रकरणानां संख्या सम्पूर्णे भारते त्रयोदश सहस्रम् अस्ति। विगत शनिवासर संध्यां यावत् सार्धैक सहस्रं प्रायः जनाः स्वस्थीभूताः सन्ति इति मन्त्रालयेन प्रतिवेदितम्। स्वस्थतामितिश्च सम्प्रति 98.76% अस्ति। आहत्य साम्प्रतं यावत् सपाद चतुःकोटिः प्रायः जनाः कोरोनातः मुक्तीभूय स्वस्थतां लब्धवन्तः। उपभोक्ता कार्यस्य खाद्य सार्वजनिक वितरणस्य मन्त्री पीयूष गोयलः कथितवान् यत् देशस्य निर्यातः सम्प्रति 15.4 अरब अमेरिकी डॉलर मितोप्यधिकः जातः। अद्य राज्यसभायां श्रीगोयलेन सम्पादितं यत् प्रशासनं निर्यातम् इतोऽपि संवर्धयितुं प्रतिबद्धम्। तेनोक्तं यत् भारतेन गत वित्तीयवर्षस्य समयावधौ 400 अरब अमेरिकी डॉलर मितस्य निर्यात लक्ष्यम् अवाप्तम्। राष्ट्रपति रामनाथ कोविन्दः तुर्कमेनिस्तानस्य यात्रायाः तृतीय दिवसे अद्य पीपल्स मेमोरियल स्मारकस्य बगत्यारलिक क्रीडा परिसरस्य अशगबातस्थस्य योग केन्द्रस्य पारम्परिक औषधि केन्द्रस्य च भ्रमणं कृतवान्। योग औषधि केन्द्रस्य उद्घाटनं 15.2 वर्षे प्रधानमन्त्रिणा श्रीमता नरेन्द्रमोदिना कृतम् आसीत्। श्रीकोविन्दः क्रीडा परिसरे महात्मा गान्धिनः प्रतिमायां पुष्पाञ्जलिं समर्पितवान्। एतदनन्तरं राष्ट्रपतिः अन्ताराष्ट्रिय सम्बन्ध संस्थाने अपि गतवान्। तत्र राष्ट्रपतिना भारत सम्बद्ध अध्ययनाय स्थापितस्य इण्डिया कॉर्नर इत्यस्यापि उद्घाटनं कृतम्। अद्य पाकिस्तानस्य राष्ट्रपतिना अलव अल्विना प्रधानमन्त्रिणः इमरान खानस्य अनुशंसानुसारं सर्वाः अपि विधानसभाः भंगीकृताः। श्रीखानेन राष्ट्रपतिः नवीनतया निर्वाचनाय अपि परामृष्टः। इतः पूर्वं राष्ट्रिय सभायाः उपाध्यक्षेण कासिम खान सुरलेन संविधानस्य पञ्चमानुच्छेदानुसारं अविश्वास प्रस्तावः अस्वीकृतः आसीत्। विपक्षी दलैः सभाध्यक्षं असद कैसरं विरुध्य कृत अविश्वास प्रस्तावानन्तरं उपाध्यक्षः सुरलः सभायाः आध्यक्षं निर्वहन् आसीत् इति वार्ताः।